पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च
प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी
दुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महा
महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ
पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाय पीताम्बराय महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि
दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे
महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्ति नाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ
दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्। ॐ पद्मनाभाये पीताम्बराये महाविष्णवे कमलालये श्रीनारायणी दुःखदुरुस्तिनाशिनी श्रीं श्रीं धनं देहि च प्रचोदयात्।